श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 3उत्तरशततमः सर्गः। कालागमनम्। कस्यचिद्वथ कालस्य रामे धर्मपथे स्थिते कालस्तापसरूपेण राजद्वारम् उपागमत्। सोऽब्रवील्लक्ष्मणं वाक्यं धृतिमन्तं यशस्विनं मां निवेदय रामाय सम्प्राप्तं कार्यगौरवात्। दूतोऽस्म्यतिबलस्याहं महर्षेः अमितौजसः रामं दिदृक्षुरायातः कार्येण हि महाबला। तस्य तद्वचनं श्रुत्वा सौमित्रिः त्वरयान्वितः न्यवेदयत रामाय तापसं तं समागतम्। जयस्व रामधर्मेण उभौ लोकौ महाद्युते दूतस्त्वां द्रष्टुमायातः तपसा भास्करप्रभः। तद्वाक्यं लक्ष्मणेनोक्तं श्रुत्वा राम उवाचः प्रवेश्यतां मुनिस्तात महौजाः तस्य वाक्यधृत्। सौमित्रिस्तु तथेत्युक्त्वा प्रावेशयत तं मुनिं ज्वलन्तमिव तेजोभिः प्रदहन्तमिवांशुभिः। सोऽभिगम्य रघुश्रेष्ठं दीप्यमानं स्वतेजसा ऋषिर्मधुरया वाचा वर्धस्वेत्याह राघवम्। तस्मै रामो महातेजाः पूजाम् अर्घ्यपुरोगमाम् ददौ कुशलमव्यग्रम् प्रष्टुमेवोपचक्रमे। पृष्टश्च कुशलं तेन रामेण वदतां वरः आसने काञ्चने दिव्ये निशसाद महायशाः। तमुवाच ततो रामः स्वागतं ते महामुने प्रापयस्व च वाक्यानि यतो दूतस्त्वमागतः। चोदितो राजसिंहेन मुनिर्वाक्यम् अभाषत द्वन्द्वमेतत् प्रवक्तव्यं हितं वै यद्यपेक्षसे। यः शृणोति निरीक्षेद्वा स वध्यो भविता तव भवेद्वै मुनिमुख्यस्य वचनं यद्यपेक्षसे। स तथेति प्रतिज्ञाय रामो लक्ष्मणमब्रवीत् द्वारि तिष्ठ महाबाहो प्रतिहारं विसर्जय। समे वध्यः खलु भवेत् कथाद्वन्द्वं समीरितं ऋषेर्मम च सौमित्रे पश्येद्वा शृणुयाच्च यः। ततो निक्षिप्य काकुत्स्थः लक्ष्मणं द्वारिसङ्ग्रहं तमुवाच मुने वाक्यं कथयस्वेति राघवः। यत् ते मनीषितं वाक्यं येन वासि समाहितः
कथयस्वाविशङ्कस्त्वं ममापि हृदि वर्तते। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 300तमः सर्गः।